अभिवादये अहम् अस्मि जयेश व्यासः अत्र भवतां भवतीनां च स्वागतं दूरदर्शन वार्ता प्रसारणे अस्मिन् अथ वार्ताः संयुक्त अरब अमीरातस्य द्विदिवसीय यात्रां संपाद्य प्रधानमंत्री श्री नरेंद्र मोदी स्वदेशं प्रति निवृत्तः यात्रायाः अंतिम चरणे ह्यः श्री मोदी दुबई नगरस्य क्रिकेट क्रीडांगणे 50,000+ भारतीयान् संबोधितवान् तेनोक्तं यद् असौ अत्र लघुभारतं पश्यति भारतवासिनां आचरणेन च भारतं गौरवम् अपि अनुभवति मन्दिराय भूमि प्रदानार्थं तेन तत्रत्य राजकुमारं प्रति कृतज्ञता ज्ञापिता महत्वाधायी खातिदेशेन सह संबंधं सुदृढीकर्तुं असौ देशस्य शासकेन प्रधानमन्त्रिणा निवेशकैश्च साकं महत्वपूर्णानि उपवेशनानि अनुष्ठितवान् तेन शून्य कार्बनोत्सर्जक हरितनगरस्य मसदरस्यापि यात्रा कृता प्रधानमंत्री अद्य बिहारस्य सहरसा जनपदे नैर्वाचनिक जनसभां संबोधयिष्यति तत्र यात्रायां प्रधानमंत्री 11 राष्ट्रीय राजमार्ग परियोजनानां आधारशिलां स्थापयिष्यति बिहाराय च विकासान्वितां 650,000 रूप्यकाणां परियोजनाम् अपि उद्घोषयति इति संभाव्यते साम्प्रतं च प्रस्तूयन्ते काश्चन द्रुतवार्ताः संयुक्त अरब अमीरातस्य यात्रायाः द्वितीये चरणे प्रधानमंत्री नरेंद्र मोदी गतदिने दुबई नगरं सम्प्राप्तः तत्र दुबई शासकेन शेख मोहम्मद बिन राशिद अल मखदूमेन असौ सत्कृतः शासकीय विज्ञापनेषु दिङ्निर्देशानाम् उल्लङ्घनार्थं सर्वोच्च न्यायालयेन केन्द्र प्रशासनाय कतिपयेभ्यः राज्य शासनेभ्यश्च सूचना प्रेषिता न्यायालयेन केन्द्र प्रशासनं पृष्टं यत् विज्ञापनानां पर्यवेक्षणार्थं 3-सदस्यात्मिका समितिः संघटिता वा नीतीश कटार हत्याकांड प्रकरणे सर्वोच्च न्यायालयेन दोषिणां दण्डः यथावत् संधारितः न्यायालये विकास विशाल सुखदेव इत्येतेषां कृते उच्च न्यायालयस्य दण्डनिर्णयः संधारितः लश्करे तैयबा संघटनस्य आतंकवादिनः नावेद याकूबस्य मिथ्या विज्ञान परीक्षणं विधातुं दिल्ल्याः एकेन न्यायालयेन राष्ट्रियान्वीक्षणाभिकरणाय अनुमतिः प्रदत्ता नावेदः अस्य मासस्य 24 दिनाङ्कं यावत् राष्ट्रियान्वीक्षणाभिकरणीय निग्रहणे स्थास्यति गोवा राज्ये लुईस बर्जर प्रकरणे प्रणजी सत्र न्यायालयेन पूर्व मन्त्रिणः चर्चिल आलेमाव इत्यस्य अथ च परियोजना निदेशकस्य आनंद वाचा सुंदरस्य प्रतिभूति याचिका प्रत्याख्याता प्रकरणेऽस्मिन् पूर्व मुख्यमंत्री दिगंबर कामतः अपराध शाखया परिपृष्टः महाराष्ट्रस्य एनसीपी विधायकः रमेश कदमः 141,000+ कोटि रूप्यकाणां तथोक्त प्रवञ्चना प्रकरणे निगृहीतः असौ अस्य मासस्य 25 दिनाङ्कं यावत् रक्षणग्रहणे प्रेषितः बिहार मुख्यमंत्री नीतीशकुमारः विधानसभा निर्वाचनानां कृते स्थान विभाजन सूत्रं पुनरीक्षितुं निराकृतवान् आसन विभाजन सूत्रांतर्गतं एनसीपी दलाय स्थानत्रयं प्रदत्तमस्ति ऋतुविज्ञान विभागेन अतिवृष्टेः प्रबोधनं प्रसारितम् आगामिषु 4 दिवसेषु उत्तरप्रदेश बिहार पश्चिम बंगाल असम राज्येषु प्रबलवृष्टेः संभावना व्यक्तीकृता थाईलैंडस्य राजधान्यां बैंकॉक नगरस्य मध्यभागे एकस्मिन् व्यावसायिक केन्द्रे दुरापादितेन विस्फोटेन 27 जनाः मृताः नैके च आहताः जाताः इरवान श्राइन स्थलं निकषा विस्फोटोऽयं दुरापादितः पाकिस्तानस्य खैबर क्षेत्रे एकस्मिन् वैमानिकाक्रमणे 15 आतंकवादिनः व्यापादिताः अफगानिस्तानस्य सीमक्षेत्रे पाकिस्तानीय सेनाद्वारा प्रवर्तिते अभियाने आतंकवादिद्वयं व्यापादितम् भारतीय गोल्फ क्रीडा प्रवीणेन अनिर्वाण लाहिडी इत्यनेन अमेरिकीय पीजीए गोल्फ नायक स्पर्धायां 5वं स्थानं प्राप्य इतिहासः विरचितः असौ कस्याश्चिदपि महद् गोल्फ नायक स्पर्धायाः 5वां स्थानभाग प्रथम भारतीय गोल्फ क्रीडकः संवृत्तः वार्ता संस्करणम् एतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्